वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं समर्पयामः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्यय प्रकरणम् अव्ययीभाव प्रकरणं च समाश्रित्य दशमं पत्रं प्रवर्तते। तत्र अव्ययीभाव समास प्रकरणे अव्ययं विभक्ति इत्यादि सूत्र शेष विचारः इत्यंशे पाठः प्रचलिष्यते। अस्य पाठस्य मुख्याः अंशाः भवन्ति प्रस्तावना, उपोद्घातः, विभक्त्याद्यर्थे उदाहरण विचारः, समया आराद इत्यादि योगे अव्ययी भाव अभावः, सूत्रोच्चारितेन अव्ययेन समासाभावः, यथार्थत्वेनैव सिद्धे सूत्रे सादृश्य ग्रहण प्रयोजन विचारः, संप्रति समृद्धि इत्यनयोर्द्वयोः शब्दयोः अर्थभेदः, अन्ते पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे प्रामुख्यं वहन्ति। अतीते पाठे गोस्त्रियोर्विसर्जनस्य इति सूत्रार्थविचारः विहितः। तत्र सूत्रे स्त्रीशब्दे स्वरितत्वेन चातुर्थिक प्रत्ययस्यैव अर्थात् स्त्रियामित्यधिकारोक्ते विहितस्य प्रत्ययस्यैव स्त्री प्रत्ययस्य ग्रहणम् इत्यंशः निरूपितः। तदनु गोकुलम् इत्यादौ ह्रस्वः आक्षिप्तः गोशब्दस्य किन्तु तद्वारणं, ततः नावीभाव दतोऽन्तु पञ्चम्याः इति सूत्रार्थविचारः कृतः। तत्र प्रसङ्गात् लिङ्गविशिष्टपरिभाषायाः अनित्यत्वं समाश्रित्य अपदिशम् इत्यत्र टच् वारितः। तदनु तृतीयं सूत्रं तृतीया सप्तम्योर्बहुळम् इति तदर्थविचारः कृतः। तत्र भाष्यप्रामाण्येन बहुलग्रहणेन नित्यम् अंभावः क्वचित् भवति इत्यंशोऽपि निरूपितः। अन्ते पाठस्य सारोऽपि प्रतिपादितः। अस्य पाठस्य उपोद्घातत्वेन रूपेण किञ्चित् उच्यते। अत्र पाठे अव्ययं विभक्ति इत्यादि सूत्रे वचन शब्दस्य कर्मसाधनत्वं, विभक्ति शब्दः विभक्त्यर्थपरः इति निरूपणं, समीपार्थकत्वेपि समया आराद इत्यादि शब्दयोगे समासाभावः, अत्यये अर्थे उदाहरण विचारः, अर्थाभावः इत्यत्र अभाव इत्येव सिद्धे सति अर्थग्रहण प्रयोजनम्, अर्थं अर्थं प्रति इति वाक्यस्यापि साधुत्वं, साग्न्यधीते इत्यत्र अधीते इति पदस्य आवश्यकता एवमाद्याः अंशाः पाठेऽस्मिन् प्रस्तोष्यन्ते। विभक्तीत्यादेरिति विभक्तिशब्देन तदर्थो लक्ष्यते। वचनशब्दः कर्मसाधनः प्रत्येकं सम्बध्यते। विभक्त्यादयश्च श्रुतत्वात् अव्ययस्यैव विशेषणानि तदाह विभक्त्यर्थादिष्विति। अत्र सुबन्तेन इत्यस्य समर्थेन इति विशेषणम्। अतएव तदुत्तर विभक्त्यर्थान्तर्भावेण एकार्थी भावः। द्वितीयाश्रित इत्यादौ समर्थेन सुबन्तेन इत्यस्य समर्थप्रकृतिक सुबन्तेनेत्यर्थः। अतएव कष्टं श्रितस्य इति परिनिष्ठित विभक्त्या समासेऽपि उत्तरपदीय विभक्त्यर्थान्तर्भावेण न सह। अतएव कष्टश्रितस्य धर्मित्यादौ षष्ठी द्वितीयान्तं समर्थम् इत्यर्थात् तदर्थान्तर्भावेण एकार्थी भावात् उक्तार्थत्वात् न द्वितीया इत्याहुः। अत्र एतस्य पाठस्य आरम्भात् प्राक् किञ्चित् निवेद्यते। वस्तुतः अव्ययं विभक्ति इत्यादि सूत्रार्थः आदाव विचारितः, अतीते पाठे विचारितः प्रागेव। तर्हि पुनः इदानीं किमर्थम् इत्युक्ते तत्र अव्ययम् इति योगो विभज्यते इत्युक्त्वा अव्ययम् इति सूत्रार्थः वर्णितः पूर्वं तावदेव। सम्प्रति विभक्ति समीप समृद्धि वृद्ध्यर्थाभावात्यया सम्प्रति इत्यादि यद्वर्तते तस्य विवरणं दीयते। अतएव अस्माभिः पाठस्य शीर्षकमपि कथमुक्तम् इत्युक्ते
अव्ययं विभक्ति इत्यादि सूत्रशेष विचारः इति। आदौ किञ्चित् सूत्रार्थः सम्पन्नः, योगविभागात् जाते सति अव्ययम् इत्यस्य सूत्रार्थस्य विचारः कृतः, सम्प्रति विभक्ति इत्यादेः विचारः क्रियते। भवतु इदानीं हरि ङि अधि अत्र लुगपेक्षया अंतरंगत्वात् ङकारस्य लुक् कुतो न इति प्रश्नः। नाम अधिहरि इति विभक्त्यर्थे उदाहरणम्। कथं विग्रहः अलौकिक विग्रहः? हरि ङि अधि सप्तम्यर्थे किल। अत्र हरि ङि अधि इत्यत्र कार्यद्वयं प्राप्नोति। किं तत् कार्यद्वयम् इत्युक्ते यदा समाससंज्ञा प्रातिपदिकत्वमादाय सुपो धातु प्रातिपदिकयोहितसूत्रेण ङि इति सप्तम्याः लुक् प्राप्नोति। एवं लशक्वतद्धिते इति सूत्रेण ङकारस्य लुक् अपि प्राप्नोति। अस्माभिः किं क्रियते? ङि इत्यस्य लुक् इति। कथम् अत्र अन्तरङ्गत्वात् ङकारस्य लोपः कुतो नास्ति इति प्रश्नः। समाधानम् अंतरंगानपीति न्यायेन लुगेव अंतरंगानपि विधीन् बहिरंगो लुग् बाधते इति परिभाषाम् आश्रित्य भवदुक्तरीत्या लशक्वतद्धिति इति सूत्रेण विधीयमानः ङकारस्य विधीयमाना इति संज्ञा अंतरंग, बहिरंगः भवति लुक्, अथापि अंतरंगान् विधीन् बहिरंगो लुग् बाधते इति न्यायेन लुगेव अत्र प्रवर्तते इत्येकः अंशः। ततः प्रश्नः, समासे अधिहरि इति पूर्णिपातः दृश्यते। अधि इति विग्रहे तु किं क्रियते? हरि ङि अधि इत्येवं रीत्या विग्रहवाक्यम् उच्यते। अत्रापि अधि हरि ङि इति कुतो न भवति? ऐक्यं भवतु उभयोरपि, नाम एकरूपता भवतु। समासे यथा अधिहरि इत्यत्र अधिशब्दस्य आदौ पूर्णिपातः कृतः, विग्रहे अपि अधिहरि ङि इति कुतो नोच्यते? अत्र समाधानमुच्यते, भवदुक्तं सत्यं, किन्तु अधि ङि इत्यनयोः समानार्थत्वं वर्तते इत्येतत् अर्थप्रदर्शनार्थं हरि ङि अधि इत्युच्यते। अन्यथा अधिहरि ङि इति वक्तुं शक्यते, किन्तु उभयोः अधि इत्येतस्य ङि इत्येतस्य च समानार्थत्व बोधनार्थं तद्रीत्या भेदेन प्रदर्शनम् इति। अनन्तरं निपातेन अभिहितेऽप्यधिकरणे वचनसामर्थ्यात् सप्तमी इति कौमुदी ग्रन्थः। निपातेन अभिहितेऽप्यधिकरणे अत्र प्रश्नः कः इत्युक्ते, वस्तुतः अधि इति निपातः, तेन निपातेनैव अधिकरणार्थरूपः उच्यते। निपातेन अभिहितेऽप्यधिकरणे तर्हि पुनः सप्तम्याः का आवश्यकता इति। यद्विभक्त्यर्थवाचक अव्ययेन, नाम सप्तम्यर्थवाचकेन अधि इत्यनेन सुबन्तस्य हरि ङि इत्यस्य समासः तद्विभक्त्यैव, नाम सप्तम्यैव यत् सुबन्तं हरि ङि इति तस्यैव अत्र ग्रहणम् इति। तदेव सामर्थ्यं। निपातेन अभिहितेऽप्यधिकरणे वचनसामर्थ्यात् सप्तमी इति कौमुदी। वचनसामर्थ्यात् नाम किमिदं वचनसामर्थ्यम् इत्युक्ते, यद्विभक्त्यर्थवाचक अव्ययेन, प्रकृते अधिहरि इत्यत्र सप्तम्यर्थवाचक अव्ययेन इत्यर्थः, सुबन्तस्य नाम हरि ङि इत्यस्य समासः तद्विभक्त्यैव, नाम सप्तमी विभक्त्यैव यत् सुबन्तं हरि ङि सुबन्तं तस्यैव अत्र ग्रहणमिति बोधनार्थं तदेव अत्र सामर्थ्यं नाम। अत एव गृहस्य उपरि इत्यत्र न अव्ययीभावः। कुतः? यद्यपि उपरि इति अधिकरणशक्तिप्रधानं, किन्तु येन सुबन्तेन इत्युक्ते गृहस्य इत्यनेन सुबन्तेन तद्घटकविभक्तिः इत्युक्ते षष्ठी गृहस्य, तदर्थः सम्बन्धः न त्वधिकरणम्। अधिहरि इत्यत्र किं जातं? हरि ङि अधि इत्युक्ते अधि इत्येतत् सप्तम्यर्थः तत्र प्रतीयते। एवं तत्र हरि ङि इत्यत्र सप्तम्यर्थः प्रतीयते हेतोः तादृशे स्थले समासः प्रवर्तते, प्रकृते तु न इति। किञ्च
गृहस्य उपरि इत्यत्र उपर्यादयः न विभक्त्यर्थमात्रे जागृते श्रूयताम् इदं सूत्रं कुत्र प्रवर्तते इत्युक्ते विभक्त्यर्थमात्रे इति कोऽर्थः विभक्त्यादयः अर्थाः एव यत्र प्रतीयन्ते नाम अस्माभिः यदुदाहरणं स्वीक्रियते विभक्त्यर्थे समीपार्थे समृद्ध्यर्थे नाम तत् अव्ययं विभक्त्यर्थमात्रकमेव स्यात् एवं समीपार्थमात्रमे तत्रैव इदं सूत्रं प्रवर्तते किन्तु उपर्यादयः शब्दाः न विभक्त्यर्थमात्रे किन्तु दिग्देशकालेष्वपि इति हेतोः अत्र गृहस्य उपरि इत्यत्र समासः न प्रवर्तते इत्यपि समाधानम् एवं स्थिते उदाहरण किमस्ति अत्र अधिहरि भक्तिः नाम हर्यधिकरणिका भक्तिः इत्यर्थः अत्र प्रश्नः प्रतेरुरसः समीपस्थात् इति समासान्तः अच् प्रत्ययः अनेन विधीयते यथा ओरसि इति प्रत्युरसं प्रतेरुरसः सप्तमी स्थात् नाम ओरसि इति इत्यर्थे प्रत्युरसं सप्तम्यर्थमात्रे प्रतिः इति कौमुदी अतः विभक्त्यर्थे अव्ययीभावश्चरितार्थः जावर्ते श्रूयताम् कुत्र चरितार्थः प्रत्युरसम् इत्यत्र अधिशब्दः शौण्डादिगणे पठितः इदानीं यत्र कुत्रापि अन्यत् प्रयोजनं नास्ति चेत् तदानीं विभक्त्यर्थे अव्ययीभावविधानसामर्थ्यात् अधि इत्यनेन अत्र समासः इति वक्तव्यम् अव्ययीभावसमासः इति किन्तु प्रत्युरसम् इत्यत्र सप्तम्यर्थमात्र अव्ययीभावसमासः चरितार्थः सम्प्रति विभक्त्यर्थे अव्ययीभावश्चरितार्थ इति हेतोः अधिः शौण्डादौ पठितः अतः सप्तमी तत्पुरुषः तत्र कुतो न इति यथा अक्षेषु शौण्डः अक्षशौण्डः इति वर्तते अत्रापि सप्तमी तत्पुरुषः कुतो न इति चेत् समाधानं उच्यते आधेयार्थप्रधानः अधिः तत्र पठितः तत्र आधेयार्थः यत् प्रधानतया यत्र तादृशः अधि तत्र पठितः इति हेतोः नात्र दोषः अनन्तरं समया आराद् इत्यादियोगे अव्ययीभावः न भवति इति सिद्धान्तः पूर्वं विधानसामर्थ्यात् इत्युक्तं नाम अव्ययीभावविधानसामर्थ्यात् एतच्च रक्षितानुसारेण रक्षितः महावैयाकरणः जैनः इति प्रतीयते तदनुसारेण इदं वस्तुतः मध्यार्थक समयाशब्दयोगे द्वितीया विधानस्य दूरार्थक आराच्छब्दयोगे पंचमी विधानस्य च चारितार्थ्यात् इदमयुक्तम् समया निकषा आराच्छब्दाः अधिकरणशक्तिप्रधानाः इति समीपमात्रवाचित्वाभावात् नैतैः समासः समीपे इति तेषाम् अर्थः अभक्षन्यायेन विभक्त्यर्थसमीपादिमात्रवृत्त्यव्ययस्यैव तेन समासात् उपशब्दस्तु तन्मात्रवाचि कृष्णसामीप्यवन्तः इति बोधात् इति बोध्यम् इति नागेशोपाध्यायः अस्य आशयः कः समया ग्रामं निकषा लङ्काम् आराद् वनात् इत्यत्र तु नाव्ययी भावः अभितः परितः अन्यारादिति द्वितीया पंचम्योर्विधान सामर्थ्यात् इति कौमुदी पंक्तिद्वयं जाग्रते श्रूयतां समयाग्रामं निकषालङ्काम् आराद्वनादित्यत्र तु नाव्ययी भावः नाम समीपार्थे यथा उपकृष्टम् इत्यत्र उपा इत्यव्ययं समीपार्थे वर्तते समयाग्रामं समया समीपार्थकम् अव्ययम् निकषालङ्कां निकषा समीपार्थकम् आराद्वनादारदि समीपार्थकं किन्तु तत्र तु समासः नास्ति कुतः इति चेत् कौमुद्याम् उक्तम् अभितः परितः समया निकषाः प्रतियोगेऽपि इत्युक्तत्वात् समया निकषा इति यद्यपि समीपार्थकम् अव्ययद्वयं किन्तु
अपितः परितः समयानिकषः प्रतियोगितो वार्तिकेन द्वितीया विभक्ति विधान सामर्थ्यात् तत्र अविभव समासो न इति। अनन्तरम् आराद्वनात् तत्र कथम् इत्युक्ते अन्याराद् इतरर्थे दिक्शब्दाञ्चोत्तरपदा जाहि युक्ते इति सूत्रेण आराद्वनाद् इत्यत्र आरात् शब्दयोगे पंचमी विभक्ति विधान सामर्थ्यात् अत्र अविभव समासः नास्ति किन्तु पंचम्येव इति कौमुदी। नागेशोपाध्याय वदन्ति रक्षितस्य मतमिदं। रक्षितः महावैयाकरणः तस्य मतमाश्रित्य इदमुक्तं। वस्तुतस्तु अन्यत् समाधानमत्र वक्तव्यं। कुत्र समयाग्रहं निकषालङ्काम् आराद्वनाद् इत्यत्र अविभव समासः कुतो नास्ति इत्युक्ते तत्र द्वितीया भक्ति विधान सामर्थ्यात् पंचमी विधान इति तु न। किं तर्हि समयान्तिकमध्ययोः इति कोशः। एतत् कोशवचन प्रामाण्येन समया इति शब्दः सामीप्यम् इत्यर्थे वर्तते, मध्ये इत्यर्थोऽपि वर्तते। अस्माभिः किमुक्तं यत्र समीपे एव अर्थे यदव्ययं तत्रैव इति। सम्प्रति मध्यार्थकोऽपि अयमिति हेतोः तत्र अविभव समासः नास्ति। तत्र द्वितीया विभक्ति विधानाय अभितः परितः समयानिकषः प्रतियोगीपि इति चरितार्थमेव भवति, सामर्थ्यादि वक्तुं न शक्यते। एवम् आरात् दूरसमीपयोः इत्यमरकोशः। आरात् शब्दः समीपे एव अर्थे नास्ति, दूरम् इत्यर्थेऽपि वर्तते। अतः दूरे अर्थे पंचमी विभक्त्यर्थम् आरादित्यत्र तच्चरितार्थम् अन्य आराध्य सूत्रे आरात् शब्दस्य उच्चारणं सार्थकमेव। अतः सामर्थ्यात् नाव्ययीभावः इति कथनं वस्तुतः दीक्षितमहाशयस्य कथनमिदं नास्ति, रक्षितस्य अनुसारेण इदमुक्तं। पूर्वमुक्तं समीपमात्रार्थकत्वे एव समासः इति। सत्यं भोः, तद्रीत्या सूत्रकारेण नोक्तं किल। विभक्ति समीप समृद्धि समीपे एव अर्थे दवित् नास्ति किल इति चेत् भोः अभक्षः वायुभक्षः इत्येवमाद्याः शब्दाः लोके श्रूयन्ते। अभक्षः इत्युक्ते अपः एव भक्षयति इति अभक्षः, वायुमेव भक्षयति इति वायुभक्षः। वस्तुतः अत्र एव शब्दः नास्ति। एव शब्द अभावेपि तत्पदमहिम्ना अवधारणार्थः तत्र गम्यते। तद्वत् अस्मिन्नपि सूत्रे अविभक्ति समीप इत्यादि सूत्रे समीप इत्येव वर्तते, किन्तु सामीप्ये एव अर्थे यदव्ययं तत्र समासः इति वक्तव्यम्। उपकृष्णम् इत्यत्र दोषः नास्ति। कुतः इत्युक्ते उपा इति अव्ययं समीपमात्रार्थकः, अतः तत्र तु अविभव समासः प्रवर्तते। कुत्र न प्रवर्तते? समय निकष आरात् इत्यादिषु न प्रवर्तते। उपाकृष्टम् इत्यद् उप इति शुद्धतया समीपमात्रार्थक इति हेतोः तत्र तु समासः भवत्येव। उपकृष्णं नाम कृष्णसामीप्यवन्तः गोपाः इति बोधः। अत्र शेखरकाराः सुमद्रं मद्राणां समृद्धिः सुमद्रम् इति कौमुदी। वचनग्रहणात् समृद्ध्यादिवाचकत्वे अव्ययी भावः। सुमद्राः इत्यादौ तु सुशब्दः द्योतकः। समृद्धाः मद्राः इति बोधात् इति नायम् अव्ययी भावः। निपातानां वाचकत्वं द्योतकत्वं च इति अत्रैव भाष्ये स्पष्टम्। उपदशादौ उपस्य समीपवर्तिपदार्थबोधकत्वेन समीपमात्रबोधकत्वाभावात् नाव्ययी भावः। विगतेति विगतारुद्धिः व्रियुद्धिः इति। यथा दुर्यवनं रुद्धेरभावः इति यावत् अर्थाभावशब्देन अर्थाभावे इति अर्थाभावशब्देन समस्यमानपदार्थाभावस्यैव ग्रहणात् अत्र तेन न सिद्धिः। अत्र प्रश्नः कः इत्युक्ते वृद्धिग्रहणं मास्तु, वृद्धिर्नाम किं? वृद्धेः अभावः। अग्रे अत्रैव सूत्रे वर्तते अर्थाभाव इति, तेनैव सिद्ध्यति किल इत्युक्ते न। कुतः?
अर्थाभावशब्देन समस्यमानपदार्थाभावस्य ग्रहणात् अत्र तेन निवृत्ति अग्रे विवरणं दास्यते तद्ध्वनयन् आह मक्षिकाणाम् अभावः निर्मक्षिकम् इत्यादिना अर्थाभावशब्देन उत्तरपदार्थाभावस्य ग्रहणं व्याख्यानात् नया तु नायं समासः अर्थाभावशब्दे नयः उपादानेन सूत्रगृहीत अव्ययेन एतत् समासः प्राप्तेः तच्च नैसूत्रे उपपादयिष्यते इति मूलं शेखरकाराण पंक्तयः विवरणं दीयते मद्राणां समृद्धि सुमद्रं वचनग्रहणेन समृद्ध्यादिवाचकत्वे एव समासः पूर्वमुक्तं सुमद्राः इति प्रयोगः वर्तते तत् कथम् इति चेत् सुमद्राः इत्यत्र यः सु इति वर्तते स तु द्योतकः सुमद्रं सुमद्राः को भेदः इत्युक्ते सुमद्रम् इति अव्ययीभावसमासे यः सु इति शब्दः श्रूयते स तु समृद्ध्यर्थवाचकः किं ज्ञातं सुमद्राः इत्यत्र यः सु इति शब्दः श्रूयते तत्र तु समृद्ध्यर्थस्य द्योतकोऽयं शब्दः अतः अत्र समासो नास्ति नाम समृद्ध्यादिवाचकं यदव्ययं वाचकं समृद्ध्याद्यर्थवाचकं यदव्ययं तदेव सुबन्तेन सह समस्यते समृद्ध्यादिद्योतकम् अव्ययं तत्र तु समासो नास्ति निपातानां वाचकत्वं द्योतकत्वं च शास्त्रसम्मतम् अत्र भाष्यं नाम सुमद्राः सुमद्रम् इह कस्मान्न भवति सुमद्राः सुमगधाः सच्छात्र इति भवद्भिः यथा मद्राणां समृद्धिः सुमद्रं स्पष्टम् अंगीक्रियते सुमद्राः इति श्रूयते सुमगधा इति श्रूयते सच्छात्र इति श्रूयते अत्रापि समृद्ध्यर्थ एव तर्हि कुतो न सु इति श्रूयते इति चेत् समृद्धौ साकल्ये इति च स एव पृच्छति समृद्ध्यर्थे प्राप्नोति अथवा साकल्ये अर्थे अविभावसमासः प्राप्नोति इत्याक्षेपः समाधानमुक्तं नैष दोषः यह कश्चित् पूर्वपदार्थप्रधानः कश्चित् उत्तरपदार्थप्रधानः न च अत्र पूर्वपदार्थप्राधान्यं वर्तते सुमद्राः सुमगधाः इत्यादिषु किं जातं पूर्वपदार्थप्राधान्यं यत्र वर्तते तत्र विभावसमासः सुमद्र यथा सुमद्रं सुमद्राः सुमगधा इत्यत्र किं जातम् उत्तरपदार्थप्रधानः अतः यत्र पूर्वपदार्थप्राधान्यं गम्यते तत्रैव समासः यथा सुमद्रमित्यत्र सुमद्राः सुमगधाः इत्यत्र तु उत्तरपदार्थप्राधान्यं गम्यते हेतोः नावीभावसमासः कुतः अवीभावसमासस्य किं लक्षणम् इत्युक्ते पूर्वपदार्थप्रधानो अव्ययी भावः इति अत्र तु भवदुक्तेषु उदाहरणेषु सुमद्राः सुमगधाः सच्छात्र इत्यादिषु तु उत्तरपदार्थप्राधान्यं वर्तते हेतोः नात्र विभावसमासः अत एव उपदशाः इत्यत्र उपस्य समीपवर्तिवाचकत्वेन नायं समासः इति अनन्तरं कौमुद्यां व्र्युद्धि इति पदं स्वीकृत्य विगता वृद्धिः व्र्युद्धिः यवनानां व्र्युद्धिः दुर्यवनम् अर्थाभावे निर्मक्षिकम् इत्यत्र इव नात्र सिद्धिः भोः इदानीं मक्षिकाणाम् अभावः निर्मक्षिकम् यथा तत्र अर्थाभावे अर्थे यथा अविभावसमासः एवं यवनानां वृद्धिः नाम कोऽर्थः अभावः विगतावृद्धिर्न अभावः तेनैव सिद्ध्यति किल अर्थाभाव इत्यनेन सिद्ध्यति पुनः अत्र वृद्धिग्रहणं किमर्थम् इति चेत् भोः निर्मक्षिकम् इत्यत्र यथा अर्थाभावे अर्थे अविभावसमासः तद्रीत्या दुर्यवनम् इत्यत्र न सिद्ध्यति कुतः इत्युक्ते अर्थाभावः इति अंशमाश्रित्य कुत्र विभावसमासः इत्युक्ते येन समस्यते तदीय अर्थाभावे सः प्रकृते यवनानाम् अभावः तथा न किन्तु तद्वृद्धेः अत्र दुर्यवनं नाम किं यवनानाम् अभावः इति नास्ति किन्तु यवनानां वृद्धेः अभावः अर्थाभाव इत्यर्थे अविभावसमासः कुत्र भवति इति चेत् मक्षिकाणाम् अभावः येन समस्यते तदीय अर्थाभावे सः अर्थाभावशब्देन उत्तरपदार्थाभावस्यैव तत्र ग्रहणम् अनन्तरं
अर्थग्रहणेन तत्रापि केवलम् अभाव इत्येसिद्धे सति अर्थग्रहणेन अयमर्थो लभ्यते समस्यमानपदजन्यप्रतीतिविशेषविरोधिन एव अभावस्य तत्र ग्रहणम् अतः तत्र निर्मक्षिकम् इत्यादिषु स्थलेष्वेव प्रवर्तते अर्थाभावे अर्थे दुर्योनम् इत्यत्र तु नास्ति इति वृद्धिग्रहणं सार्थकमेव अत एव अभावार्थकेन नया नायं समासः अभावार्थक नै वर्तते तेन तु समासः नास्ति कुतः इत्युक्ते पूर्वमेव उक्तं तेन घटः पटो न अभावः इति गम्यते अतः अभावे अर्थे यथा तत्र निर्मक्षिकं तद्वत् अत्रापि भवतु इत्युक्ते अस्माभिः उक्तं किल येन समस्यते तदीयार्थाभावे सः इति घटः पटो न इति तद्रीत्यर्थः नास्ति अनन्तरम् अर्थग्रहणेन प्रतियोगिभूतः यः बहिर्विद्यमानो अर्थः तत्र अयं तेन निर् इत्यनेन शशशृङ्गजादि शब्दानां न समासः यथा मक्षिकाणां भवः निर्मक्षिक इति जातं तद्रीत्या शृङ्गस्य अभावः निश्शशशृङ्गम् इत्यत्र तु न भवति कुतः प्रतियोगिभूतः यः बहिर्विद्यमानः अर्थः इत्युक्ते शशशृङ्गम् इति बहिर्विद्यमानपदार्थः कुत्रापि नास्ति इति हेतु तत्र नायं समासः अनन्तरम् अत्यये अर्थे उदाहरणम् इदानीं विचार अत एव अत्ययग्रहणं चरितार्थं तदुदाहरणं निर्हिमं निश्शीतम् इति वृत्युक्तमेव युक्तम् अतः तदर्थत्वाभावात् अतिहिमम् इत्युक्ते तदतिशयस्यैव प्रतीतेः अत्यय शब्दे अतेः सूत्रगृहीतव्यया च इति दिक् इति नागेशस्य पङ्क्तयः अत्र अत एव इत्युक्ते ध्वंसस्यापि तादृशप्रतियोगिसमानाधिकरणत्वाभावादेव अत्ययग्रहणं चरितार्थम् पूर्वमुक्तं किल अभावे एव अर्थे सिद्धे सति वृद्धिग्रहणं किमर्थम् इति प्रश्नः कृतः समाधानम् उक्तं तद्रीत्या पुनः प्रश्नः अभावे अर्थे सिद्धे अत्ययो नाम ध्वंसः ध्वंसो नाम अभावे कश्चन विशेषः तर्हि अभावे इत्यनेन सिद्ध्यति किल पुनः किमर्थम् अत्यग्रहणम् इत्युक्ते तत्र समाधानम् उक्तं किमुक्तं ध्वंसस्यापि तादृशप्रतियोगिसमानाधिकरणत्वाभावादेव इति अत्र अत्ययः नाम ध्वंसः नाम अतिक्रमः यथा अतीतानि हिमानि निर्हिमम् इति उदाहरणं दातव्यम् अर्थाभावः अत्ययः कः भेदः इत्युक्ते जाग्रते श्रूयताम् अर्थाभावो नाम क्वचिद्देशे सर्वदैव वस्तुभावः सर्वदापि यथा निर्मक्षिकं मक्षिकाणां भावः इत्युक्ते कस्मिंश्चित् प्रदेशविशेषे न कदापि मक्षिकाः भवन्ति चेत् अत्ययो नाम न तथा पूर्वं मक्षिकाः आसन् अनन्तरं तेषां नाशः जातः अत्ययो नाम उत्पत्त्यभावः निर्हिमम् अतः यथा निर्हिमम् इत्यत्र पूर्वं हिममासीत् इदानीं नास्ति अतः अतिहिमम् इति तु अत्र उदाहरणं न वक्तव्यं निर्हिमम् इत्येव वक्तव्यं कुतः अतिहिमम् इत्यनेन हिमस्य अतिशयः इत्यर्थ एव बुद्धौ आयाति न तु हिमस्य अभावः इति किञ्च अन्यो विषयः अतेः सूत्रोच्चारितत्वेन अत्ययः विभक्ति समीप सुमृद्धि पुर्युद्धि अर्थाभाव अत्यया इत्यत्र अतिशब्दः वर्तते अतः सूत्रोच्चारितेन अव्ययेन न समास इति सिद्धान्तः पूर्वमागतः अग्रे समागमिष्यति ततः अतिहिमम् इति सूत्रोच्चारितम् अव्ययमिति अति इति हेतोः इदम् उदाहरणमत्र न देयं किन्तु निर्हिमम् इत्येव दातव्यम् अनन्तरं सूत्रोच्चारितेन अव्ययभावेन समासाभावः इति पूर्वमुक्तं यथा निद्रा सम्प्रति न युज्यते इति अतिनिद्रम् इत्युदाहरणं दत्तं सम्प्रति न युज्यते इति प्रतीकमादाय नागेशस्य व्याख्यानं वृत्तौ युजिक्रियान्तर्भावेणैव एकार्थी भावः अतिनिद्रणं सम्प्रति न युज्यते वृत्तौ नाम अतिनिद्रमित्यत्र युजिक्रियान्तर्भावेणैव एकार्थी भावः तर्हि अतिनिद्रमासीत् इत्यादौ तथा व्यवहारविषये अतिनिद्रशब्दस्य लक्षणा इति बोध्यम् अग्रे विवरणं दीयते शब्दप्रादुर्भावेत्यस्य
ಶಬ್ದ ವಿಷಯಕ ಪ್ರಕಾಶಾರ್ಥೇನ ಅವ್ಯಯೇನ ಸಮಾಸ ಇತ್ಯರ್ಥಃ. ಭಾಷ್ಯ ಪ್ರಯೋಗೆ ಇತಿ ನಾಮ ತತಃ ಪಶ್ಚಾತ್ ಶಬ್ದೇನ ತನಾಯಂ ಸಮಾಸ ತತಃ ಪಶ್ಚಾತ್ ಸ್ರಂಸ್ಯತೆ ಧ್ವಂಸ್ಯತೆ ಚ ಇದು ಭಾಷ್ಯ ಪ್ರಯೋಗಾತ್ ಇತಿ. ಅಚಃ ಪರಸ್ಮಿನ್ನಿತಿ ಸೂತ್ರೇ ಅಯಂ ಪ್ರಯೋಗಃ. ಇದಮೇವ ನಾಗೇಶೋಪಾದೇಶ ವೈಶಿಷ್ಟ್ಯಂ. ಯತ್ರ ಕುತ್ರಾಪಿ ಯತ್ಕಿಮಪಿ ವಾಕ್ಯಂ ಕುತ್ರ ಭಾಷ್ಯೇ ವರ್ತತೆ ಇತ್ಯುಕ್ತೆ ಝಟತಿ ತತ್ಸತ್ ಸೂತ್ರಸ್ಥಂ ಭಾಷ್ಯಂ ಪ್ರದರ್ಶಯತಿ. ತತಃ ಪಶ್ಚಾತ್ ಸ್ರಂಸ್ಯತೆ ಧ್ವಂಸ್ಯತೆ ಚ ಭಾಷ್ಯ ಪ್ರಯೋಗಃ ಇತಿ ದೀಕ್ಷಿತಮಹಾಶಯೇನ ಉಕ್ತಂ. ಕುತ್ರ ಭಾಷ್ಯೆ इति चेत् अचः परस्मिन् सूत्रे अयं प्रयोगः. एतद् भाष्य प्रयोगात् एतत् सूत्रे तत्तदर्थबोधकपदघटकतया गृहीतेन अव्ययेन तत्तदर्थकेन नायं समासः इति लभ्यते. अत एव यथा सादृश्ये इति सूत्रे सादृश्यसम्पत्ति इति प्राप्नोति इति भाष्ये उक्तं. यथा शब्देन तु भवत्येव उत्तरसूत्रारम्भात् इति भावः. अत्र नागेशोपाध्यायस्य पंक्तीनां विवरणम्. असंप्रत्यर्थे उदाहरणम् अतिनिद्रं निद्रा संप्रद नियुज्यते इत्यर्थः वर्णितः. अत्र युज्यते इत्यत्र युज समाधौ इति अकर्मकोऽयं धातुः. नाम निद्राकर्तृक वर्तमानयुक्तत्वा भावः. जाग्रते स्मृतां कस्मिन् अर्थे अयं समासः असंप्रति नाम संप्रति न युज्यते. अतएव निद्राकर्तृक वर्तमानयुक्तत्वा भावः. अत्र प्रश्नः भोः असंप्रति इत्यनेन संप्रति इत्यस्मिन् अर्थे यन्न भवति तत्रैव इति. अतएव निद्राकर्तृक वर्तमानयुक्तत्वा भावः इति वर्तमानकालः अत्र स्वीकृतः. तर्हि भूते अतिनिद्रमासीत् इति प्रयोगः. अतिनिद्रम् आसीत् एतावत् अतिनिद्रम् इति प्रयोगः कुत्र कर्तव्यः? निद्रा संप्रति न युज्यते इति वर्तमाने काले अयं प्रयोगः कर्तव्यः. किन्तु क्वचित् प्रयोगः अतिनिद्रमासीत् इति. आसीत् स्पष्टं ज्ञायते भूते काले. तर्हि अत्र कथम् इति चेत् समाधानं लाक्षणिकोऽयं प्रयोगः. लक्षणे अयं प्रयोगः स्वीकृतः इति. अनन्तरं शब्दप्रादुर्भावे उदाहरणम् इति हरि. हरि इति शब्दनाम इति हरि इत्यत्र हरिशब्दः शब्दस्वरूपपरः. इति हि प्रकाशे अर्थे शब्द विषय प्रकाशार्थेन अव्ययेन इति न हरिशब्दस्य समासः. नाम हरिशब्द प्रकाशः हरिशब्दस्य नाम सर्वत्रापि हरि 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 इति श्रूयते इत्यर्थः. पश्चादर्थे अनुविष्णु पश्चात् शब्दस्य तु नायं समासः. अचः परस्मिन् सूत्रे ततः पश्चात् स्रंस्यते इति भाष्य प्रयोगः. स्पष्टमत्र कुत्र इति नागेशोपाध्यायेन उक्तम्. अनेन भाष्य प्रयोगेण ततः पश्चात् स्रंस्यति इत्यनेन सूत्रोपात्तेन अव्ययेन नायं समासः इति लभ्यते. तर्हि यथा पूर्वम् इत्यादिषु कथम् इति चेत् यथा भक्ति इत्यादिषु स्थलेषु कथम् इति चेत् यथा शब्देन तु भवत्येव. कुतः इत्युक्ते अग्रे यथा सादृश्ये असादृश्ये अर्थे यथा शब्दः न समस्यते इत्युक्ते सादृश्ये भिन्ने अर्थे समस्यते इत्येव अर्थः इति. अत एव तत्र यथाशक्ति यथा बलम् इत्युदाहरणं सङ्गच्छते. एवं स्थिते अर्थम् अर्थं प्रति इति वाक्यम्. इदं वाक्यं साधु भवति वा न वा इति विचारः कृतः. कुतः एवं विचारः इत्युक्ते ननु नित्यसमासत्वात् वाक्यं दुर्लभं. नित्यसमासोऽयम् अव्ययविभक्ति इत्यादिना सूत्रेण विहितः. अतः कथम् अत्र वाक्यं? यतोहि अविग्रहः नित्यसमासः इति लक्षणद्वयं वर्तते. अविग्रहः अश्वपदविग्रहो वा नित्य सम्प्रति तु तत्र अविग्रहः नित्यसमासः. तर्हि तत्र कथं वाक्यम् इत्यतः प्रतिशब्दस्य इति. इदं प्राचामनुरोधेन वस्तुतः प्रतिस्थानम् इत्यादौ षत्व अभाव संपादनेन सा चरितार्था. तस्मात् अर्थम् अर्थं प्रति प्रत्यर्थम् इति स्वरूपसूत्रादिस्थ भाष्य प्रयोगादेव यदा द्विर्वचनं तदा प्रतिशब्दस्य वीप्सादिवृत्तित्व अभावात् समास अप्राप्य वाक्यं साधु इति तत्त्वम्. वृत्तौ द्विर्वचनं तु न समासेन वीप्सायाः द्योतितत्वात् इति हयवरट्सूत्रे कैयटः. प्रतिना तस्याः उक्तत्वात् इति तत्त्वम्. योग्यता वीप्सा पदार्थान् सादृश्यान् यथार्थाः अनुरूपनं रूपस्य योग्यम्. अर्थम् अर्थं प्रति प्रत्यर्थम्
प्रतिशब्दस्य वीप्सायां कर्मप्रवचने स्मुग्या विधान सामर्थ्यात् द्वितीया गर्भं वाक्यमपि इति कौमुदी अयमाशयः। अत्र प्रश्नः एतद्विहितसमासः नित्यः नाम अनेन सूत्रेण यः समासः अव्ययविभक्त्यादिना यः समासः सः नित्यः प्रत्यर्थम् इत्येव स्यात्। कथम् अर्थम् अर्थं प्रति समाधानं लक्षणेत्थं भूताख्यान भागवीप्सासु प्रतिपरिणमः सूत्रेण वीप्सायामर्थे प्रत्ययः कर्मप्रवचने संज्ञा अस्ति इति हेतोः कर्मप्रवचने इत्युक्ते सूत्रेनुसारेण द्वितीया भक्तौ अर्थम् अर्थं प्रति अतः वाक्यं साध्वेव इति समाधानं। किन्तु प्राचां रीत्या इदं समाधानं वस्तुतस्तु इदम् अन्य समाधानं वक्तव्यं। प्रतिस्थानम् इति प्रयोगः वर्तते। अत्र वस्तुतः उपसर्गा सुनोति इत्यादिना सूत्रेण षत्वं प्राप्तं, किन्तु कर्मप्रवचनीयेन उपसर्गत्व बाधितत्वात् अत्र कर्मप्रवचनीय संज्ञा गत्युपसर्ग संज्ञापवादः इति कौमुदी। कर्मप्रवचनीय संज्ञा यस्य उच्यते तत्र गति संज्ञा उपसर्ग संज्ञा प्राप्नोति चेत् सा बाध्यते, तदा कर्मप्रवचन संज्ञैव। अतः कर्मप्रवचनेन उपसर्गत्व बाधितत्वात् तत्र प्रतिस्थानमित्यत्र उपसर्गासुन इत्यादिना षत्वं न भवति इत्यर्थः। अतः तत्समाधानं न युज्यते। तर्हि कथं द्वितीयान्तघटितं वाक्यम् इत्युक्ते कुत्र अर्थम् अर्थं प्रति इति चेत् स्वरूपसूत्रे भाष्ये स्वरूपाणाम् एकशेषोक्तिसूत्रे भाष्ये अर्थम् अर्थं प्रति प्रत्यर्थम् इति भाष्यकारैः प्रयोगः कृतः। अतः तत् प्रमाणतया अत्र वाक्यं भवति। हैवर्ड् सूत्रभाष्यस्थ कैयटोपि अत्र मानम्। अत्र भाष्यं हैवर्ड् सूत्रे भाष्ये अनर्थकास्तु वर्णाः प्रतिवर्णम् अर्थानुपलब्धेः किमिदं प्रतिवर्णमिति वर्णं वर्णं प्रति प्रतिवर्णम् इति हैवर्ड् सूत्रे भाष्यम्। अत्र किमिदं प्रतिवर्णम् इत्यत्र किमिदम् इति प्रतीकमादाय कैटोपाध्यायेन उक्तम् असमासशङ्कया प्रश्नः वीप्सार्थकेन समासेन उत्तरम्। समासेनैव वीप्सा द्योतिता इति दुर्वचनं न भवति इति। अत्र शेखरकरः शक्तिम् अनतिक्रम्येति परावरयोगे च इत्युक्त्वा परावरत्वं च बौद्धं हरेः सादृश्यमिति हरिटा सह इत्यलौकिकं वक्ष्यमाणेनेति। अत्र सूत्रालेखः वैचित्र्यार्थः। यथा सूत्रेषु उत्तरत्र कृतस्य पूर्वत्र अपकर्षणं वैचित्र्याय तद्वत्। अनन्तरम् अनुज्येष्ठं कार्यं कृतम् अनुज्येष्ठं प्रणमति इत्यादौ करणत्वेन अन्वयात् परिनिष्ठितविभक्त्या समासम् अभिप्रेत्य आह ज्येष्ठस्य आनुपूर्व्येण इति। आनुपूर्व्यं नाम क्रमः पूर्वं क्रमेण इत्यनुपूर्वम् इति सूत्रगृहीताव्ययेनापि अनुना समासः। पूर्वं किमुक्तं सूत्रगृहीतेन अव्ययेन समासो न अव्ययीभाव समासो न भवति। अत्र तु सूत्रगृहीतेनाप्यनुना समासः भवति। कुतः? एतस्मात् सूत्रप्रयोगात्। युगपच्छब्देन तु न समासः सूत्रगृहीतत्वात्। उभयत्रापि स्वार्थे शै नाम यौगपद्यम् आनुपूर्व्यम् इत्यत्र आनुपूर्वी एव आनुपूर्व्यं युगपदे योगपद्यम् इति तद्ध्वनयन्नाह चक्रेण युगपदिति गुणभूते इति व्याख्यानात् सादृश्येति स्वार्थे शै इति भावः। अत्र नागेशाशयः शक्तिम् अनतिक्रम्य यथा शक्ति हरेः सादृश्यं सहरि वक्ष्यमाणेन सहस्य सह इति कौमुदी। शक्तिम् अनतिक्रम्य यथाशक्ति जातम्। अनन्तरं सादृश्य अर्थे हरेः सादृश्यं सहरि। अत्र सहरि इत्यत्र सह इति शब्दः वक्ष्यमाणेन सहस्य सह इति कौमुदी। अत्र पदार्थ अनतिवृत्तौ यथा शब्दः शक्तिम् अनतिक्रम्य पदार्थ अनतिवृत्तौ पदं शक्ति इति पदं तदर्थः शक्तिः तस्याः अनतिवृत्तिः नाम अनतिक्रमः यथा शक्ति करोति नाम शक्त्यनतिक्रमेण करोति इत्यर्थः। अनन्तरं सादृश्ये अर्थे सहरि सादृश्यं नाम किं तुल्यता हरि टा सह सहरि इत्यत्र अनेन सूत्रेण समासः सादृश्ये अर्थे प्रायसंज्ञा सुबलु वक्ष्यमाणेन इत्युक्ते अव्ययीभावे च काले इति सूत्रेण सहस्य स्थाने स इत्यादेशः भवति। यथा अत्र दृष्टान्तः पूर्वं किमुक्तम् इत्युक्ते वैचित्र्याय इत्युक्तम्
अत्रैव वक्तव्ये अग्रे कथं वैचित्र्य कथमित्युक्ते अष्टन आविभक्तौ इत्यत्र रायो हलि इत्यत्र हलि इत्यस्य अपकर्ष यथा तद्वत् वस्तुतः रायो हलि इति सूत्रमुक्त्वा अनन्तरम् अष्टनाविभक्तौ इति वक्तुं शक्यते किन्तु तथा न कृतं भगवता पाणिना आदौ अष्टनाविभक्तौ तदनन्तरं रायो हलि हलि इति पदम् उत्तरसूत्रात् तत्र अपगृह्यते कथमिदं वैचित्र्याय अतः अत्रैव सूत्रे वक्तव्ये अग्रे कथनं वैचित्र्याय अनन्तरं ज्येष्ठस्य आनुपूर्वेण अनुज्येष्ठम् इति कौमुदी आनुपूर्व्यं नाम अनुक्रमः अनुज्येष्ठं कार्यं कृतम् इत्यादौ क्रमस्य करणत्वेन अन्वयः परिनिष्ठितविभक्त्या समाससूचनाय ज्येष्ठस्य आनुपूर्व्येण वस्तुतः ज्येष्ठस्य आनुपूर्व्यम् इत्यर्थे आनुपूर्वेण वक्तुं शक्यते किन्तु कौमुद्याङ्कं कृतं ज्येष्ठस्य आनुपूर्वेण पूर्वमेतादृशप्रयोगः आगताः राजकुमार्यः इत्यत्र राज्ञः कुमार्याः राजकुमार्याः नाम परिनिष्ठितविभक्त्या समाससूचनाय ज्येष्ठस्य आनुपूर्वेण तृतीयाविभक्तिप्रयोगः कृतः पूर्वक्रमेण अनुपूर्वं सूत्रकारप्रयोगात् अनुना समासः अनन्तरं योगपद्यं चक्रेण युगपत् सचक्रं योगपद्यं नाम एककालता युगपत् इत्यनेन अव्ययेन नायं समासः प्राग्वत् आनुपूर्व्यं योगपद्यम् इत्युभयत्रापि चतुर्वर्णादीनां स्वार्थ्योपसंख्यानम् इति वार्तिकेन स्वार्थे शै पूर्वमुक्तम् आनुपूर्वे एव आनुपूर्यं युगपदे योगपद्यं सादृश्ये सदृशः सख्या ससखी यथार्थत्वेनैव सिद्धे गुणभूतेऽपि सिद्धये इति ससखी इति सादृश्यवतः प्राधान्यम् अत्र जागृते विलोक्यताम् ससखी इत्यत्र सादृश्यस्य प्राधान्यं नास्ति किन्तु सादृश्यवतः अव्ययार्थ अप्राधान्याद् समासो न स्यात् अतः इदम् इति अनन्तरं सम्पत्तिसमृद्ध्योः अर्थभेदः कः इति चेत् नाम स्थूलतः पश्यामश्चेत् उभयोः समानार्थत्वं प्रतीयते चेत् नैव अर्थभेदः अस्ति कथं सम्पत्तिसमृद्ध्योः पर्यायत्वम् आशङ्क्याः वृद्धेरिति धनधान्यादेरित्यर्थः अनुरूपः योग्यः आत्मनः समस्यमानोत्तरपदस्य भावः प्रवृत्तिनिमित्तं क्षत्रत्वादिः सम्पत्तिः इत्यर्थः सक्षत्रमित्यत्र क्षत्रियाणां योग्यं क्षात्रम् इत्यर्थः अनन्तरं साकल्यर्थे तृणमपि इति साकल्यबोधकाव्ययेन समासः समासस्य नित्यत्वात् अश्वपदविग्रहो दर्शितः तृण ट सः इत्यलौकिकम् अपरित्यज्येति अपरित्यज्य नाम तृणमपरित्यज्य भुङ्क्ते परावरयोगे च इति सूत्रेण क्त्वा तद्योगस्य बौद्धः न त्वत्रेति तृणेन सह भुङ्क्ते इति बोधोत्तरं यस्तृणानि भक्षयेत् स कथम् अन्यत् परित्यजेत् इति प्रतीतेः पश्यन्तु लौकिकन्यायोऽयं यस्तृणानि भक्षयेत् सः कथम् अन्यत् परित्यजेत् इति प्रतीतेः सकलं भोज्यम् अत्ति इत्यत्रैव तात्पर्यं न तु तृणमत्ति इत्यत्र अनन्तरं साग्निधीते इत्यत्र अधीते इत्यस्य आवश्यकता अग्निग्रन्थपर्यन्तम् इति बहुरीयौ द्वितीयान्तं ग्रन्थः अन्यपदार्थः अधीते इत्यस्य तु न समासे अंतर्भावः मानाभावात् अन्त्यत्वं साहित्यञ्च सहार्थः अन्त्याग्निग्रन्थसहितम् इति बोधः अग्नि ट सः इत्यलौकिकं न च तदधीते इत्यण्प्रसङ्गः वैकल्पिकत्वात् इति शेखरग्रन्थः विवरणं पर्यन्तशब्दः अन्त्यार्थ अग्निग्रन्थ पर्यन्तं पर्यन्तम् इत्युक्ते अन्त्यम् इत्यर्थः अग्निग्रन्थः पर्यन्तः नाम अन्त्यः यस्य इत्यर्थे अग्निग्रन्थपर्यन्तः इत्यर्थः विग्रहे नाम अग्निग्रन्थपर्यन्तम् अधीते अतः विग्रहवाक्ये अधीते इति श्रूयते इति हेतोः अध्ययनक्रिया समासे अंतर्भूता इति तु न कुतः इत्युक्ते केवलम् अग्निग्रन्थपर्यन्तं स एव अर्थः साग्नि इत्यत्र वर्तते अधीते इत्यर्थः तत्र अन्तर्भूतः कुतः इत्युक्ते प्रमाणाभावात् इति अनन्तरं साग्नि इत्यत्र सः इति शब्दः इति पूर्वमुक्तम् अग्निटा सः इति लौकिकं सः इत्युक्ते अन्त्यत्वं साहित्यञ्च तथा च
अन्त्याग्निग्रन्थसहिताध्ययनम् इति बोधः साग्नि इत्यत्र। तदुपरि शङ्का, तर्हि साग्नि इत्यस्मात् तदधीते तद्वेद इति सूत्रेण अधीते अर्थे अण् कुतो न इत्युक्ते वैकल्पिकत्वात्, नाम समर्थानां प्रथमाद्वा इत्युक्तमिति हेतोः वैकल्पिकत्वात् अण् प्रत्ययः न प्रवर्तते। अनया रीत्या अस्मिन् पाठे अव्ययविभक्ति इत्यादि सूत्रे वचनशब्दस्य उच्यते असौ इति वचनमिति कर्मसाधनत्वं, विभक्तिशब्दः विभक्त्यर्थपरः इति निरूपणं, समीपार्थकत्वेपि समया आराद इत्यादियोगे समासः न प्रवर्तते इति प्रतिपादितम्। अत्यये अर्थे उदाहरणविचारः, नाम दीक्षितोक्तम् उदाहरणं न समीचीनम् इति। अर्थाभाव इत्यत्र अर्थग्रहणप्रयोजनम्, अर्थम् अर्थं प्रति वाक्यस्य साधुत्वं, साग्न्यधीते इत्यत्र अधीते इति पदस्य आवश्यकता इत्येवमाद्याः अंशाः अत्र विस्तरेण महता विचारिताः इति शम्।